दर्शकम 13 हिरण्याक्ष वध हिरण्याक्षं ताव द्वारद भवदनवेशण परम् चरन्दन सामवर्ते पायसि निज जङ्घा परिमिते भवत् भक्तोगत्वा कपडपडु धीर शनैरुजे नुजमभिनिन्दं स्तव बलम् समायाविष्णुर्हरति भवदीयां वसुमदीं। प्रभो कष्टं कष्टं किमिदमिति तेनापि गदितः नदन् क्वासौ क्वासा स मुनिना दर्शितपथो सम्प्रावद्धरणिधरमुद्यन्तमुदका अहो आरण्योऽयम् मृग इति हसन्दम् बहुतरैर्दुरुक्तैर्विध्यन्तम् दिदि सुदमवज्ञाय भगवन् ृष्ट्वा दंष्ट्राशिरसि चकितां स्वे नमः सा पयोथावाथाय प्रसवमुदयुङ्क्तामृथविधौ कदा दैते त्वमभिः गृहीतोऽन्न नियुद्धेन क्रीडन् खडरवोत्कृष्टौत्सुक्यात् मिलति सुरसङ्घे द्रुतमम् निरुन्ध्या सन्ध्याद प्रथममिति धात्रा जगदिशे गदो मर्ते तस्मिंस्तव खलु गदायां दिदि भुवो गदा खादात् भूमौ छडिदि पदिदाया महहोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा षे तद शूलं कालप्रदिमऋषिदैत्ये विसृजति त्वयि चिन्दत्येतत्करकलितचक्रप्रहरणाद समारुष्टो मुष्ट्या स खलु विदुदंस्त्वां गणन् माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितथखनरोषान्धमनसं गरिष्ठापिर्मुष्टि रभिघ्नन्दमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपादप्रमथित गळद्रक्तो वक्त्रादवदृशिभिः तदा त्वामुद्दामप्रमदभरविद्योऽहृदया मुनीन्द्रा सान्द्रापि स्तुतिभिरनुवन्नत्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि चतुर्होदारोङ्क्रौसृगविवदने चोदरयिणा ग्रहाजिह्वायां ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वरद कलदेशेऽप्युपसदः ्रैरित्यादिस्तवनमुखरैर्मोदिदमना महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यम् सम्प्राप्तः सुखरसविहारी मधुरिपा निरन्ध्यारोगं मे सकलमभिवातालयपदे सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द